सर्वेभ्यो नमो नमः। अद्यतनीय कक्षायां भवतां सर्वेषां स्वागतम्। अद्य अस्माकं चर्चायाः विषयः वर्तते शास्त्राध्ययनस्य सामान्यप्रयोजनानि। पूर्वकक्षासु अस्माभिः चर्चा कृता आसीत् किं नाम शास्त्रं वा शास्त्रमिति शब्दस्य किं तात्पर्यं, शास्त्रस्य निर्वचनं, विविधानि शास्त्राणि, विशेषरीत्या 18 संख्याकानां विद्यानां परिचयः, अनुबन्धचतुष्टयम् इत्यादिषु विषयेषु अस्माभिः चर्चा कृता आसीत्। अद्य अस्माकं विषयः अत्र वर्तते शास्त्राध्ययनस्य सामान्यप्रयोजनानि। भवन्तः प्रायः जानीयुः प्रयोजनं कस्य प्रयोजनं, शास्त्राणाम् अध्ययनस्य प्रयोजनं वा शास्त्राध्ययनस्य प्रयोजनं द्विविधं भवति वा द्विधा निर्धारितं भवति। एकं भवति विशिष्टं प्रयोजनम्, अन्यत् सामान्यं प्रयोजनम्। सामान्य प्रयोजनं नाम किं वा सामान्य प्रयोजनानि सर्वेषां शास्त्राणां कृते सामान्यानि भवन्ति। तर्हि विशिष्ट प्रयोजनानि कानि? विशिष्टानां शास्त्रविशेषाणाम् अध्ययनस्य प्रयोजनानि भवन्ति विशिष्ट प्रयोजनानि। विशिष्ट प्रयोजनानि इत्यत्र साहित्यशास्त्रस्य अध्ययनस्य प्रयोजनं, व्याकरणस्य प्रयोजनं, वेदान्ताध्ययनस्य प्रयोजनं, ज्योतिषस्य प्रयोजनम् एवं प्रकारेण। तर्हि अद्य वयम् अत्र चर्चां कुर्मः सामान्य प्रयोजनानि कानि वर्तन्ते। शास्त्राध्ययनस्य सामान्य प्रयोजनानि। तर्हि आगच्छन्तु, अत्र वयं पश्यामः। सर्वादौ शास्त्र परंपरायाः संरक्षणं, शास्त्र ज्ञान संपादनं च। शास्त्राध्ययनस्य प्रथमं प्रयोजनं किमस्ति? शास्त्र परंपरायाः संरक्षणम्। अस्माकं भारतीय ज्ञान परंपरायां यानि शास्त्राणि वर्तन्ते तेषां शास्त्राणां संरक्षणं कर्तव्यं भवति। एवमेव शास्त्र ज्ञान संपादनं, छात्रेषु सामाजिकेषु शास्त्र ज्ञानं संपादयति। एवमेव अत्र आगच्छति विविधानां शास्त्राणां परिचयः। अस्माकं भारतीय वाङ्मयेषु कानि कानि शास्त्राणि वर्तन्ते तेषां सर्वेषां शास्त्राणां परिचय प्रदानम् एव सामान्य प्रयोजनं वर्तते। एवमेव भारतीय ज्ञान प्रणाल्याः परिचयः। भारतीय ज्ञान प्रणाली जानन्ति? इदानीम् अस्माकं राष्ट्रीय शिक्षा नीतिः 2020 एषा शिक्षा नीतिः अपि भारतीय ज्ञान प्रणाल्याः उपरि अधिकं महत्त्वं ददाति। इदानीम् अस्माकं भारतवर्षस्य सर्वासु शिक्षा संस्थासु, सर्वेषु विश्वविद्यालयेषु भारतीय ज्ञान प्रणाल्याः अनुसारं शिक्षा व्यवस्था संचालनीया भवति। शिक्षायां, भारतीय शिक्षा व्यवस्थायां भारतीयता भवेत्। एतदर्थं भारतीय ज्ञान प्रणाल्याः परिचय प्रदानमेव शास्त्राध्ययनस्य सामान्य प्रयोजनं वर्तते। अवगच्छन्ति? एवमेव विविध शास्त्रीय पद्धतीनां, शास्त्रीय रीतीनां च परिचय प्रदानम्। विविधानि शास्त्राणि वर्तन्ते। 18 विद्याः, भारतीय दर्शनानि, तत्र आस्तिक दर्शनानि, नास्तिक दर्शनानि। एवमेव आधुनिक युगस्य आवश्यकतानुगुणं बहूनि शास्त्राणि प्रादुर्भूतानि वर्तन्ते। तत्तत् शास्त्रेषु का पद्धतिः अनुसृता अस्ति, का च रीतिः समाश्रिता वर्तते।
तस्याः पद्धतेः तस्याः रीतेश्च ज्ञानाय शास्त्रम् अध्येतव्यम्। एवमेव अत्र वयं जानीमः शास्त्राणां सामाजिक सांस्कृतिक वैज्ञानिक महत्वानां प्रतिपादनम्। इदानीन्तन समाजे सामाजिक परिवर्तनाय समाजस्य विकासाय शास्त्राणां कः कः आवश्यकताः सन्ति, कः कः उपयोगिताः वर्तन्ते, तत्तत् शास्त्राणां सामाजिक महत्वं किं, सांस्कृतिकं महत्वं किं, वैज्ञानिकं महत्वं किम्, एवमेव आध्यात्मिकं महत्वं, धार्मिकं महत्वम्, एतेषां सर्वेषां महत्वानां ज्ञानसम्पादनमेव शास्त्राध्ययनस्य प्रयोजनं वर्तते। तथैव वयमत्र जानीमः शास्त्राध्ययनेन मानवीयमूल्यबोधस्य विकासः, मानवीयमूल्यबोधस्य विकासः, सच्चरित्रतायाः विकासः, नैतिकमूल्यबोधस्य विकासः 2020 राष्ट्रीय शिक्षा नीतेः आधार सिद्धान्तेषु अपि उक्तं वर्तते। किं? छात्राणां वा छात्रेषु नैतिकमूल्यबोधस्य विकासः, मानवीयमूल्यबोधस्य विकासः। इदानीन्तन समाजे छात्रेषु बालकेषु सामाजिकेषु मानवीयमूल्यबोधस्य अभावः परिलक्ष्यते। तर्हि मानवीयमूल्यबोधस्य विकासाय शास्त्राणाम् अध्ययनं कर्तव्यम्। शास्त्रेषु तादृशः विषयाः वर्णिताः वर्तन्ते येषां विषयाणाम् अध्ययनेन सामाजिकेषु मानवीयमूल्यानां विकासः भविष्यति। तथैव शास्त्रीयभाषया विषयप्रतिपादनाय सामर्थ्योत्पादनम्। शास्त्रीयभाषायाः ज्ञानम् अस्माभिः भाषायाः विविधरूपाणि चर्चितानि वर्तन्ते। विविधेषु शास्त्रेषु इदानीम् अस्माभिः चर्चा कृता पद्धति, शैली, रीतिः भिन्ना भिन्ना भवति। तर्हि भिन्न भिन्न शास्त्रेषु किं कीदृश्यः शास्त्रीयभाषाः प्रयुक्ताः वर्तन्ते, तासां भाषाणां प्रतिपादनाय छात्रेषु सामाजिकेषु सामर्थ्यसम्पादनम्। ओके, एवमेव अग्रे सरामः। अत्र पुनः विशिष्टशास्त्रेषु शास्त्रार्थं कर्तुं छात्रेषु सामर्थ्योत्पादनम्। बहूनि शास्त्राणि वर्तन्ते, विशिष्टानि शास्त्राणि साहित्यं, व्याकरणं, दर्शनं, वेदान्तः, न्यायः, पुराणं, मीमांसा इत्यादीनि शास्त्राणि अस्माकं भारतीय ज्ञानपरम्परायां विलसन्ति। तर्हि विशिष्टेषु शास्त्रेषु छात्राणां सामर्थ्यं भवेत् इति शास्त्राध्ययनस्य सामान्य प्रयोजनं वर्तते। किं कर्तुं? शास्त्रार्थं कर्तुं। छात्रः शास्त्रार्थं कर्तुं शास्त्रीय विषयं स्वीकृत्य स्वप्रतिभां सम्पादयितुं, स्वदक्षताम् उपस्थापयितुं, स्वदक्षतां प्रदर्शयितुं यथा सन्नद्धाः भवेयुः। एतदर्थम् उत्तरदायिकः शास्त्रमेव उत्तरदायी भवति। शास्त्रस्य एव एतादृशं प्रयोजनम् अस्ति यत् छात्रेषु शास्त्रार्थं कर्तुं योग्यतां सम्पादयति। एवमेव शास्त्र विशेषे वाद विवादं तर्कं विश्लेषणं च कर्तुं सामर्थ्योत्पादनं स एव विषयः। वाद विवादं कर्तुं, तर्कं कर्तुं, शास्त्रेषु प्रतिपादितानां सिद्धान्तानां, सूत्राणां, विषयाणां विश्लेषणं कर्तुं, संश्लेषणं कर्तुं छात्राः सन्नद्धाः भवेयुः, सिद्धाः भवेयुः, समर्थाः भवेयुः इति
शास्त्राणां सामान्य प्रयोजनं वर्तते। एवमेव शास्त्रीय भाषाणां ज्ञानेन सह तासां प्रयोगाय सामर्थ्योत्पादनं शास्त्रीय भाषाणां ज्ञानं भवेत्। ज्ञानादनन्तरं यत्र आवश्यकता भवति तादृशीषु परिस्थितिषु तस्याः शास्त्रीय भाषायाः प्रयोगः छात्रैः सामाजिकैः कर्तव्यः इति शास्त्राध्ययनस्य सामान्यं प्रयोजनम्। एवमेव शास्त्रीय पदावलीनां ज्ञानम् अवबोधः प्रयोगसामर्थ्योत्पादनं च शास्त्रीय पदावलीनां ज्ञानम्। पारिभाषिक शब्दः अनेके वर्तन्ते, तेषां पारिभाषिक शब्दानां ज्ञानपुरस्सरं प्रयोगं कर्तुं छात्रेषु सामर्थ्योत्पादनमेव शास्त्रस्य वा शास्त्राध्ययनस्य सामान्य प्रयोजनं वर्तते। एवमेव शास्त्रलेखन कौशलस्य भाषणस्य च विकासः शास्त्रीयरीत्या शास्त्रीय भाषया छात्रः लेखनं कर्तुं समर्थः भवेयुः। एवमेव शास्त्रीय भाषायाः प्रयोगं कृत्वा छात्रः भाषणं कर्तुं सिद्धः भवेयुः इति शास्त्राध्ययनस्य प्रयोजनं वर्तते। एवमेव अत्र शास्त्रसर्जनक्षमतायाः विकासः, शास्त्राणां सर्जनं, शास्त्राणां निर्माणं, नवीनानां शास्त्राणां लेखने अपि सर्जने अपि निर्माणे अपि छात्रः सामाजिकः सिद्धः भवेयुः इति शास्त्राणि अध्येतव्यानि। शास्त्राणाम् अध्ययनेन तादृशं ज्ञानं सम्भवति, तादृशी दक्षता आगच्छति, तदनन्तरं शास्त्राणां सर्जनं कर्तुं छात्रः समर्थः भवेयुः इति शास्त्रं वदति। एवमेव अत्र वर्तते शास्त्रज्ञानपरीक्षणानां परिचयः। शास्त्रज्ञानसम्पादने बहूनि परीक्षणानि प्रयुक्तानि भवन्ति। छात्रेषु शास्त्रज्ञानं कीदृशं वर्तते, कियत् वर्तते इति हेतोः बहूनि परीक्षणानि शास्त्रेषु उल्लिखितानि वर्तन्ते। यथा शास्त्रार्थः, अन्त्याक्षरी, समस्यापूर्ति, शलाका परीक्षा, प्रहेलिका, श्लोकरचना, एवं प्रकारेण बहूनि परीक्षणानि वर्तन्ते। एतेषां सर्वेषां परीक्षणानां ज्ञानं भवति कथं? शास्त्राणाम् अध्ययनेन। तर्हि शास्त्राध्ययनस्य किं प्रयोजनं? शास्त्रज्ञानपरीक्षणानां परिचयं कारयति। एवमेव अनेन प्रकारेण शास्त्राध्ययनस्य सामान्य प्रयोजनानि इतोपि वर्तन्ते, तथैव विशिष्ट प्रयोजनानि अपि सन्ति। विशिष्ट शास्त्राणां विशिष्ट प्रयोजनानि, तेषां विशिष्ट प्रयोजनानां विषये वयम् अग्रिमकक्षायाम् आलोचयामः। अद्य तावत् अत्रैव भवामः, पुनर्मिलामः अग्रिमकक्षायां। तावत्पर्यन्तं भवद्भ्यः सर्वेभ्यः धन्यवादं समर्पयामि। नमो नमः। पुनर्मिलामः।